श्री शिव पंचानन स्तोत्र प्रालेयाचलमिन्दुकुन्द धवल गोक्षीरफेन प्रभं भस्माभ्यङ्गमनङ्ग देह दहन ज्वालावलीलोचन विष्णु ब्रह्ममरुद्गणार्चित पदं ऋग्वेदनादोदय वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमं गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्ठस्थलं भ्रूविक्षेपकटाक्षवीक्षणलसत् संसक्तकर्णोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तरं संवरताग्नितटितप्रतप्तकनक प्रस्पर्धितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अरधेन्दोद्युतिभालपिङ्गलजटा भारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभं व्यावृत्तपीङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणि प्रोत्फुल्लदाष्ट्राङ्कुरं सरपप्रोतकपालशुक्तिसकलं व्याकीर्णसच्छेखरं वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयं व्यक्ताव्यक्तनिरूपितं च परमं षट्त्रिंशत्त्वाधिकं तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वदनं खव्यापितेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरेर्विमाने क्रीडन्ति नन्दनवने सह लोकपाले प्रालेयाचलमिन्दुकुन्द गोक्षीरफेन प्रभं भस्माभ्यङ्गमनङ्ग देह दहन ज्वालावलीलोचन विष्णु ब्रह्ममरुद्गणार्चित पदं ऋग्वेदनादोदय वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमं गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्ठस्थलं भ्रूविक्षेपकटाक्षवीक्षणलसत् संसक्तकर्णोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तरं संवरताग्नितटितप्रतप्तकनक
प्रस्पर्धिते जोमया गंभीरध्वनि सामवेदजनकं ताम्राधरं सुन्दरम् अरधेन्दोद्युतिभालपिङ्गलजटा भारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभा व्यावृत्तपीङ्गेक्षणा कर्णोद्भासितभोगिमस्तकमणि प्रोत्फुल्लदाष्ट्राङ्कुरा सर्पप्रोतकपालशुक्तिसकला व्याकीर्णसच्छेखरा वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयं व्यक्ताव्यक्तनिरूपितं च परमं षट्त्रिंशत्त्वाधिकं तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारदिसमस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वदनं खव्यापितेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरेर्विमाने क्रीडन्ति नन्दनवने सह लोकपाले प्रालेयाचलमिन्दुकुन्दधवला गोक्षीरफेनप्रभं भस्माभ्यङ्गमनङ्गदेहदहना ज्वालावलीलोचना विष्णो ब्रह्ममरुद्गणार्चितपदं ऋग्वेदनादोदयं वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमं गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्ठस्थलं भ्रूविक्षेपकटाक्षवीक्षणलसत् संसक्तकर्णोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तरं संवरताग्नितटितप्रतप्तकनक प्रस्पर्धिते जोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अरधेन्दोद्युतिभालपिङ्गलजटा भारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभा व्यावृत्तपीङ्गेक्षणा कर्णोद्भासितभोगिमस्तकमणि प्रोत्फुल्लदाष्ट्राङ्कुरा सर्पप्रोतकपालशुक्तिसकला व्याकीर्णसच्छेखरा वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयं व्यक्ताव्यक्तनिरूपितं च परमं षट्त्रिंशत्त्वाधिकं तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः
ओंकारदि समस्त मंत्र जनकं सूक्ष्मातिसूक्ष्मं परं वंदे पंचममीश्वरस्य वदनं खव्यापि तेजोमयम् एतानि पंचवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरैर्विमाने क्रीडन्ति नन्दनवने सह लोकपाले प्रालेयाचलमिन्दुकुन्दधवला गोक्षीरफेन प्रभां भस्माभ्यङ्गमनङ्गदेहदहना ज्वालावलीलोचना विष्णो ब्रह्ममरुद्गणार्चितपदं ऋग्वेदनादोदयं वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमं गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्ठस्थलं भ्रूविक्षेपकटाक्षवीक्षणलसत् संसक्तकर्णोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तरं संवरताग्नितटितप्रतप्तकनक प्रस्पर्धितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दोद्युतिभालपिङ्गलजटा भारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभां व्यावृत्तपीङ्गेक्षणा कर्णोद्भासितभोगिमस्तकमणि प्रोत्फुल्लदाष्ट्राङ्कुरं सर्पप्रोतकपालशुक्तिसकला व्याकीर्णसच्छेखरं वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयं व्यक्ताव्यक्तनिरूपितं च परमं षट्त्रिंशत्त्वाधिकं तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओंकारदि समस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परं वन्दे पंचममीश्वरस्य वदनं खव्यापि तेजोमयम् एतानि पंचवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरैर्विमाने क्रीडन्ति नन्दनवने सह लोकपाले प्रालेयाचलमिन्दुकुन्दधवला गोक्षीरफेन प्रभां भस्माभ्यङ्गमनङ्गदेहदहना ज्वालावलीलोचना विष्णु ब्रह्ममरुद्गणार्चितपदं ऋग्वेदनादोदयं वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमं गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्ठस्थलं
भ्रुवीक्षेपकटाक्षवीक्षणलसत् संसक्तकर्णोत्पला स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तरम् संवरताग्नितटितप्रतप्तकनक प्रस्पर्धिते जोमया गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अरधेन्दोद्युतिभालपिङ्गलजटा भारप्रबद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभा व्यावृत्तपीङ्गेक्षण कर्णोद्भासितभोगिमस्तकमणि प्रोत्फुल्लदाष्ट्राङ्कुरा सरपप्रोतकपालशुक्तिसकल व्याकीर्णसच्छेखर वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदय व्यक्ताव्यक्तनिरूपितं च परमं षट्त्रिंशत्त्वाधिकं तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारदिसमस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वदनं खव्यापितेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरेर्विमाने क्रीडन्ति नन्दनवने सह लोकपाले प्रालेयाचलमिन्दुकुन्दधवला गोक्षीरफेनप्रभं भस्माभ्यङ्गमनङ्गदेहदहना ज्वालावलीलोचना विष्णो ब्रह्ममरुद्गणार्चितपदं ऋग्वेदनादोदयं वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमं गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्ठस्थलं भ्रुवीक्षेपकटाक्षवीक्षणलसत् संसक्तकर्णोत्पला स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तरम् संवरताग्नितटितप्रतप्तकनक प्रस्पर्धिते जोमया गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अरधेन्दोद्युतिभालपिङ्गलजटा भारप्रबद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभा व्यावृत्तपीङ्गेक्षण कर्णोद्भासितभोगिमस्तकमणि प्रोत्फुल्लदाष्ट्राङ्कुरा
सर्प प्रोत कपाल शुक्ति सकल व्याकीर्ण सच्छेखर वंदे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदय व्यक्ताव्यक्तनिरूपितं च परमं षट्त्रिंशत्त्वाधिकं तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओंकारदि समस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वदनं खव्यापितेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरेर्विमाने क्रीडन्ति नन्दनवने सह लोकपाले प्रालेयाचलमिन्दुकुन्दधवला गोक्षीरफेन प्रभां भस्माभ्यङ्गमनङ्गदेहदहना ज्वालावलीलोचना विष्णु ब्रह्ममरुद्गणार्चितपदां ऋग्वेदनादोदयं वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमं गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्ठस्थलं भ्रूविक्षेपकटाक्षवीक्षणलसत् संसक्तकर्णोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तरम् संवरताग्नितटितप्रतप्तकनका प्रस्पर्धितेजोमया गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अरधेन्दोद्युतिभालपिङ्गलजटा भारप्रबद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभा व्यावृत्तपीङ्गेक्षणा कर्णोद्भासितभोगिमस्तकमणि प्रोत्फुल्लदाष्ट्राङ्कुरा सर्पप्रोतकपालशुक्तिसकल व्याकीर्णसच्छेखर वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदय व्यक्ताव्यक्तनिरूपितं च परमं षट्त्रिंशत्त्वाधिकं तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओंकारदि समस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वदनं खव्यापितेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरेर्विमाने क्रीडन्ति नन्दनवने सह लोकपाले प्रालेयाचलमिन्दुकुन्दधवला
गोक्षीरफेन प्रभां भस्माभ्यङ्गमनङ्गदेहदहना ज्वालावलीलोचना विष्णो ब्रह्ममरुद्गणार्चितपदं ऋग्वेदनादोदयं वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमं गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्ठस्थलं भ्रूवीक्षेपकटाक्षवीक्षणलसत् संसक्तकर्णोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तरं संवरताग्नितटितप्रतप्तकनक प्रस्पर्धितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अरधेन्दोद्युतिभालपिङ्गलजटा भारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणि प्रोत्फुल्लदाष्ट्राङ्कुरं सरपप्रोतकपालशुक्तिसकल व्याकीर्णसच्छेखरं वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयं व्यक्ताव्यक्तनिरूपितं च परमं षट्त्रिंशत्त्वाधिकं तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारदिसमस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वदनं खव्यापितेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरेर्विमाने क्रीडन्ति नन्दनवने सह लोकपाले प्रालेयाचलमिन्दुकुन्दधवला गोक्षीरफेन प्रभां भस्माभ्यङ्गमनङ्गदेहदहना ज्वालावलीलोचना विष्णो ब्रह्ममरुद्गणार्चितपदं ऋग्वेदनादोदयं वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमं गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्ठस्थलं भ्रूवीक्षेपकटाक्षवीक्षणलसत् संसक्तकर्णोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तरं संवरताग्नितटितप्रतप्तकनक प्रस्पर्धितेजोमयं गम्भीरध्वनिसामवेदजनकं
ताम्राधरं सुन्दरम् अर्धेन्दोद्युतिभालपिङ्गलजटा भारप्रबद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभा व्यावृत्तपीङ्गेक्षण कर्णोद्भासितभोगिमस्तकमणि प्रोत्फुल्लदाष्ट्राङ्कुरा सर्पप्रोतकपालशुक्तिसकल व्याकीर्णसच्छेखर वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयम् व्यक्ताव्यक्तनिरूपितं च परमं षट्त्रिंशत्त्वाधिकं तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारदिसमस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परम् वन्दे पञ्चममीश्वरस्य वदनं खव्यापितेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरेर्विमाने क्रीडन्ति नन्दनवने सह लोकपाले प्रालेयाचलमिन्दुकुन्दधवल गोक्षीरफेनप्रभं भस्माभ्यङ्गमनङ्गदेहदहन ज्वालावलीलोचन विष्णो ब्रह्ममरुद्गणार्चितपदं ऋग्वेदनादोदयं वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमं गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्ठस्थलं भ्रूवीक्षेपकटाक्षवीक्षणलसत् संसक्तकर्णोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तरम् संवरताग्नितटितप्रतप्तकनक प्रस्पर्धितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दोद्युतिभालपिङ्गलजटा भारप्रबद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभा व्यावृत्तपीङ्गेक्षण कर्णोद्भासितभोगिमस्तकमणि प्रोत्फुल्लदाष्ट्राङ्कुरा सर्पप्रोतकपालशुक्तिसकल व्याकीर्णसच्छेखर वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयम् व्यक्ताव्यक्तनिरूपितं च परमं षट्त्रिंशत्त्वाधिकं तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारदिसमस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परं
वन्दे पञ्चममीश्वरस्य वदनं खव्यापि तेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरैर्विमाने क्रीडन्ति नन्दनवने सह लोकपाले प्रालेयाचलमिन्दुकुन्दधवला गोक्षीरफेन प्रभां भस्माभ्यङ्गमनङ्गदेहदहना ज्वालावलीलोचना विष्णो ब्रह्ममरुद्गणार्चितपदं ऋग्वेदनादोदयं वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमं गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्ठस्थलं भ्रूवीक्षेपकटाक्षवीक्षणलस संसक्तकर्णोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तरं संवरताग्नितटितप्रतप्तकनक प्रस्पर्धितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अरधेन्दोद्युतिभालपिङ्गलजटा भारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभां व्यावृत्तपीङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणि प्रोत्फुल्लदाष्ट्राङ्कुरं सरपप्रोतकपालशुक्तिसकला व्याकीर्णसच्छेखरं वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयं व्यक्ताव्यक्तनिरूपितं च परमं षट्त्रिंशत्त्वाधिकं तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वदनं खव्यापि तेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरैर्विमाने क्रीडन्ति नन्दनवने सह लोकपाले।